परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। साङ्ख्ययोगः। साङ्ख्ययोगः। सञ्जय उवाच। सञ्जय उवाच। तं तथा कृपयाविष्टम्। तं तथा कृपयाविष्टम्। अश्रुपूर्णाकुलेक्षणम्। अश्रुपूर्णाकुलेक्षणम्। विषीदन्तमिदं वाक्यम्। विषीदन्तमिदं वाक्यम्। उवाच मधुसूदनः। उवाच मधुसूदनः। श्रीभगवानुवाच। श्रीभगवानुवाच। कुतस्त्वाकश्मलमिदम्। कुतस्त्वाकश्मलमिदम्। विषमे समुपस्थितम्। विषमे समुपस्थितम्। अनार्यजुष्टमस्वर्ग्यम्। अनार्यजुष्टमस्वर्ग्यम्। अकीर्तिकरमर्जुन। अकीर्तिकरमर्जुन। क्लैब्यं मास्मगमः पार्थ। क्लैब्यं मास्मगमः पार्थ। नैतत्त्वय्युपपद्यते। नैतत्त्वय्युपपद्यते। क्षुद्रं हृदय दौर्बल्यम्। क्षुद्रं हृदय दौर्बल्यम्। त्यक्त्वोत्तिष्ठ परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच। अर्जुन उवाच। कथं भीष्ममहं सङ्ख्ये। कथं भीष्ममहं सङ्ख्ये। द्रोणं च मधुसूदन। द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि। इषुभिः प्रतियोत्स्यामि। पूजार्हा वरिसूदन। पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान्। गुरून् हत्वा हि महानुभावान्। श्रेयो भोक्तुं भैक्ष्यमपीह लोके। श्रेयो भोक्तुं भैक्ष्यमपीह लोके। हत्वार्थकामांस्तु गुरूनिहैव। हत्वार्थकामांस्तु गुरूनिहैव। भुञ्जीय भोगान् रुधिरप्रदिग्धान्। भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयः। न चैतद्विद्मः कतरन्नो गरीयः। यद्वा जयेम यदि वा नो जयेयुः। यद्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामः। यानेव हत्वा न जिजीविषामः। तेव स्थिताः प्रमुखे धार्तराष्ट्राः। तेव स्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः। कार्पण्यदोषोपहतः स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेताः। पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे। शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात्। न हि प्रपश्यामि ममापनुद्यात्। यच्छोकमुच्छोषणमिन्द्रियाणाम्। यच्छोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमावसपत्नमृद्धम्। अवाप्य भूमावसपत्नमृद्धम्। राज्यं सुराणामपि चाधिपत्यम्। राज्यं सुराणामपि चाधिपत्यम्। सञ्जय उवाच। सञ्जय उवाच। एवमुक्त्वा हृषीकेशम्। एवमुक्त्वा हृषीकेशम्। गुडाकेशः परन्तप। गुडाकेशः परन्तप। न योत्स्य इति गोविन्दम्। न योत्स्य इति गोविन्दम्। उक्त्वा तूष्णीं बभूवः। उक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः। तमुवाच हृषीकेशः। प्रहसन्निव भारत। प्रहसन्निव भारत। सेनयोरुभयोर्मध्ये। सेनयोरुभयोर्मध्ये। विषीदन्तमिदं वचः। विषीदन्तमिदं वचः। श्रीभगवानुवाच। श्रीभगवानुवाच। अशोच्यानन्वशोचस्त्वम्। अशोच्यानन्वशोचस्त्वम्। प्रज्ञावादांश्च भाषसे। प्रज्ञावादांश्च भाषसे। गतासून गतासूंश्च। गतासून गतासूंश्च। नानुशोचन्ति पण्डिताः। नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं। न त्वेवाहं जातु नासं। न त्वन्नेमे जनाधिपाः। न त्वन्नेमे जनाधिपाः। न चैव न भविष्यामः। न चैव न भविष्यामः। सर्वे वयमतः परम्। सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे। देहिनोऽस्मिन् यथा देहे। कौमारं यौवनं जरा। कौमारं यौवनं जरा। तथा देहान्तरप्राप्तिः। तथा देहान्तरप्राप्तिः। धीरस्तत्र न मुह्यति। धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय। मात्रा स्पर्शास्तु कौन्तेय। शीतोष्णसुखदुःखदाः। शीतोष्णसुखदुःखदाः। आगमापायिनो नित्याः। आगमापायिनो नित्याः। तां स्थितिक्षस्व भारत। तां स्थितिक्षस्व भारत। यं हि न व्यथयन्त्येते। यं हि न व्यथयन्त्येते। पुरुषं पुरुषर्षभ। पुरुषं पुरुषर्षभ। समदुःखसुखं धीरम्। समदुःखसुखं धीरम्। सोऽमृतत्वाय कल्पते। सोऽमृतत्वाय कल्पते। नासतो विद्यते भावः। नासतो विद्यते भावः। नाभावो विद्यते सतः। नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तः। उभयोरपि दृष्टोऽन्तः। त्वनयोस्तत्त्वदर्शिभिः। त्वनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि। अविनाशि तु तद्विद्धि। येन सर्वमिदं ततम्। येन सर्वमिदं ततम्। विनाशमव्ययस्यास्य। विनाशमव्ययस्यास्य। न कश्चित् कर्तुमर्हति। न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहाः। अन्तवन्त इमे देहाः। नित्यस्योक्ताः शरीरिणः। नित्यस्योक्ताः शरीरिणः। अनाशिनो प्रमेयस्य। अनाशिनो प्रमेयस्य। तस्माद्युध्यस्व भारत। तस्माद्युध्यस्व भारत। य एनं वेत्ति हन्तारम्। य एनं वेत्ति हन्तारम्। यश्चैनं मन्यते हतम्। यश्चैनं मन्यते हतम्। उभौ तौ न विजानीतः। उभौ तौ न विजानीतः। नायं हन्ति न हन्यते। नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित्। न जायते म्रियते वा कदाचित्। नायं भूत्वा भविता वा न भूयः। नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणः। अजो नित्यः शाश्वतोऽयं पुराणः। न हन्यते हन्यमाने शरीरे। न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यम्। वेदा विनाशिनं नित्यम्। य एनमजमव्ययम्। य एनमजमव्ययम्। कथं स पुरुषः पार्थ। कथं स पुरुषः पार्थ। कङ्घातयति हन्तिकम्। कङ्घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय। वासांसि जीर्णानि यथा विहाय। नवानि गृह्णाति नरोपराणि। नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। नैनं दहति पावकः। न चैनं क्लेदयन्त्यापः। न चैनं क्लेदयन्त्यापः। न शोषयति मारुतः। न शोषयति मारुतः। अच्छेद्योऽयमदाह्योऽयम्। अच्छेद्योऽयमदाह्योऽयम्। अक्लेद्यो शोष्य एव च। अक्लेद्यो शोष्य एव च। नित्यः सर्वगतस्थाणुः। नित्यः सर्वगतस्थाणुः। अचलोऽयं सनातनः। अचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयम्। अव्यक्तोऽयमचिन्त्योऽयम्। अविकार्योऽयमुच्यते। अविकार्योऽयमुच्यते। तस्मादेवं विदित्वैनं। तस्मादेवं विदित्वैनं। नानुशोचितुमर्हसि। नानुशोचितुमर्हसि। अथ चैनं नित्यजातम्। अथ चैनं नित्यजातम्। नित्यं वा मन्यसे मृतम्। नित्यं वा मन्यसे मृतम्। तथापि त्वं महाबाहो। तथापि त्वं महाबाहो। नैवं शोचितुमर्हसि। नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः। जातस्य हि ध्रुवो मृत्युः। ध्रुवं जन्म मृतस्य च। ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे। तस्मादपरिहार्येऽर्थे। न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि। अव्यक्तादीनि भूतानि। व्यक्तमध्यानि भारत। व्यक्तमध्यानि भारत। अव्यक्तनिधनान्येव। अव्यक्तनिधनान्येव। तत्र का परिदेवना। तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यः शृणोति। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। श्रुत्वाप्येनं वेद न चैव कश्चित्। देही नित्यमवध्योऽयम्। देही नित्यमवध्योऽयम्। देहे सर्वस्य भारत। देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि। तस्मात् सर्वाणि भूतानि। न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य। स्वधर्ममपि चावेक्ष्य। न विकम्पितुमर्हसि। न विकम्पितुमर्हसि। धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत्। धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत्। क्षत्रियस्य न विद्यते। क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नम्। यदृच्छया चोपपन्नम्। स्वर्गद्वारमपावृतम्। स्वर्गद्वारमपावृतम्। सुखिनः क्षत्रियाः पार्थ। सुखिनः क्षत्रियाः पार्थ। लभन्ते युद्धमीदृशम्। लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्म्यम्। अथ चेत्त्वमिमं धर्म्यम्। सङ्ग्रामं न करिष्यसि। सङ्ग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च। ततः स्वधर्मं कीर्तिं च। हित्वा पापमवाप्स्यसि। हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि। अकीर्तिं चापि भूतानि। कथयिष्यन्ति ते व्ययाम्। कथयिष्यन्ति ते व्ययाम्। सम्भावितस्य चाकीर्तिः। सम्भावितस्य चाकीर्तिः। मरणादतिरिच्यते। मरणादतिरिच्यते। भयाद्रणादुपरतम्। भयाद्रणादुपरतम्। मंस्यन्ते त्वां महारथाः। मंस्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः। येषां च त्वं बहुमतः। भूत्वा यास्यसि लाघवम्। भूत्वा यास्यसि लाघवम्। अवाच्यवादांश्च बहून्। अवाच्यवादांश्च बहून्। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। निन्दन्तस्तव सामर्थ्यम्। निन्दन्तस्तव सामर्थ्यम्। ततो दुःखतरं नु किम्। ततो दुःखतरं नु किम्। हतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्। जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्तिष्ठ कौन्तेय। तस्मादुत्तिष्ठ कौन्तेय। युद्धाय कृतनिश्चयः। युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा। सुखदुःखे समे कृत्वा। लाभालाभौ जयाजयौ। लाभालाभौ जयाजयौ। ततो युद्धाय युज्यस्व। ततो युद्धाय युज्यस्व। नैवं पापमवाप्स्यसि। नैवं पापमवाप्स्यसि। एषा ते भिहिता साङ्ख्ये। एषा ते भिहिता साङ्ख्ये। बुद्धिर्योगे त्विमां शृणु। बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ। बुद्ध्या युक्तो यया पार्थ। कर्मबन्धं प्रहास्यसि। कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽस्ति। नेहाभिक्रमनाशोऽस्ति। प्रत्यवायो न विद्यते। प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य। स्वल्पमप्यस्य धर्मस्य। त्रायते महतो भयात्। त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः। व्यवसायात्मिका बुद्धिः। एकेह कुरु नन्दन। एकेह कुरु नन्दन। बहुशाखाह्यनन्ताश्च। बहुशाखाह्यनन्ताश्च। बुद्धयो व्यवसायिनाम्। बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचम्। यामिमां पुष्पितां वाचम्। प्रवदन्त्यविपश्चितः। प्रवदन्त्यविपश्चितः। वेदवादरताः पार्थ। वेदवादरताः पार्थ। नान्यदस्तीति वादिनः। नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपराः। कामात्मानः स्वर्गपराः। जन्मकर्मफलप्रदाम्। जन्मकर्मफलप्रदाम्। क्रियाविशेषबहुलाम्। क्रियाविशेषबहुलाम्। भोगैश्वर्यगतिं प्रति। भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानाम्। भोगैश्वर्यप्रसक्तानाम्। तयापहृतचेतसाम्। तयापहृतचेतसाम्। व्यवसायात्मिका बुद्धिः। व्यवसायात्मिका बुद्धिः। समाधौ न विधीयते। समाधौ न विधीयते। त्रैगुण्यविषया वेदाः। त्रैगुण्यविषया वेदाः। निस्त्रैगुण्यो भवार्जुन। निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्थः। निर्द्वन्द्वो नित्यसत्त्वस्थः। निर्योगक्षेम आत्मवान्। निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने। यावानर्थ उदपाने। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके। तावान् सर्वेषु वेदेषु। तावान् सर्वेषु वेदेषु। ब्राह्मणस्य विजानतः। ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते। कर्मण्येवाधिकारस्ते। मा फलेषु कदाचन। मा फलेषु कदाचन। मा कर्मफलहेतुर्भूः। मा कर्मफलहेतुर्भूः। मा ते सङ्गोऽस्त्वनन्यः। सङ्गोऽस्त्वकर्मणि। माते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्माणि। योगस्थः कुरु कर्माणि। सङ्गं त्यक्त्वा धनञ्जय। सङ्गं त्यक्त्वा धनञ्जय। सिद्ध्यसिद्ध्योः समो भूत्वा। सिद्ध्यसिद्ध्योः समो भूत्वा। समत्वं योग उच्यते। समत्वं योग उच्यते। दूरेण ह्यवरं कर्म। दूरेण ह्यवरं कर्म। बुद्धियोगाद्धनञ्जय। बुद्धियोगाद्धनञ्जय। बुद्धौ शरणमन्विच्छ। बुद्धौ शरणमन्विच्छ। कृपणाः फलहेतवः। कृपणाः फलहेतवः। बुद्धियुक्तो जहातीह। बुद्धियुक्तो जहातीह। उभे सुकृतदुष्कृते। उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व। तस्माद्योगाय युज्यस्व। योगः कर्मसु कौशलम्। योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि। कर्मजं बुद्धियुक्ता हि। फलं त्यक्त्वा मनीषिणः। फलं त्यक्त्वा मनीषिणः। जन्मबन्धविनिर्मुक्ताः। जन्मबन्धविनिर्मुक्ताः। पदं गच्छन्त्यनामयम्। पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलम्। यदा ते मोहकलिलम्। बुद्धिर्व्यतितरिष्यति। बुद्धिर्व्यतितरिष्यति। तदा गन्तासि निर्वेदम्। तदा गन्तासि निर्वेदम्। श्रोतव्यस्य श्रुतस्य च। श्रोतव्यस्य श्रुतस्य च। श्रुतिविप्रतिपन्ना ते। श्रुतिविप्रतिपन्ना ते। यदा स्थास्यति निश्चला। यदा स्थास्यति निश्चला। समाधावचला बुद्धिः। समाधावचला बुद्धिः। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। अर्जुन उवाच। अर्जुन उवाच। स्थितप्रज्ञस्य का भाषा। स्थितप्रज्ञस्य का भाषा। समाधिस्थस्य केशव। समाधिस्थस्य केशव। स्थितधीः किं प्रभाषेत। स्थितधीः किं प्रभाषेत। किमासीत व्रजेत किम्। किमासीत व्रजेत किम्। श्रीभगवानुवाच। श्रीभगवानुवाच। प्रजहाति यदा कामान्। प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः। स्थितप्रज्ञस्तदोच्यते। स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनाः। दुःखेष्वनुद्विग्नमनाः। सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। वीतरागभयक्रोधः। वीतरागभयक्रोधः। स्थितधीर्मुनिरुच्यते। स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहः। यः सर्वत्रानभिस्नेहः। तत्तत् तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि। नाभिनन्दति न द्वेष्टि। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायम्। यदा संहरते चायम्। कूर्मोऽङ्गानीव सर्वशः। कूर्मोऽङ्गानीव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यः। इन्द्रियाणीन्द्रियार्थेभ्यः। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। निराहारस्य देहिनः। निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य। रसवर्जं रसोऽप्यस्य। परं दृष्ट्वा निवर्तते। परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय। यततो ह्यपि कौन्तेय। पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। हरन्ति प्रसभं मनः। हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य। तानि सर्वाणि संयम्य। युक्त आसीत मत्परः। युक्त आसीत मत्परः। वशे हि यस्येन्द्रियाणि। वशे हि यस्येन्द्रियाणि। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः। ध्यायतो विषयान् पुंसः। सङ्गस्तेषूपजायते। सङ्गस्तेषूपजायते। सङ्गात् सञ्जायते कामः। सङ्गात् सञ्जायते कामः। कामात् क्रोधोऽभिजायते। कामात् क्रोधोऽभिजायते। क्रोधाद् भवति सम्मोहः। क्रोधाद् भवति सम्मोहः। सम्मोहात् स्मृतिविभ्रमः। सम्मोहात् स्मृतिविभ्रमः। स्मृतिभ्रंशाद् बुद्धिनाशः। स्मृतिभ्रंशाद् बुद्धिनाशः। बुद्धिनाशात् प्रणश्यति। बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु। रागद्वेषवियुक्तैस्तु। विषयानिन्द्रियैश्चरन्। विषयानिन्द्रियैश्चरन्। आत्मवश्यैर्विधेयात्मा। आत्मवश्यैर्विधेयात्मा। प्रसादमधिगच्छति। प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां। प्रसादे सर्वदुःखानां। हानिरस्योपजायते। हानिरस्योपजायते। प्रसन्नचेतसो ह्याशु। प्रसन्नचेतसो ह्याशु। बुद्धिः पर्यवतिष्ठते। बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य। नास्ति बुद्धिरयुक्तस्य। न चायुक्तस्य भावना। न चायुक्तस्य भावना। न चाभावयतः शान्तिः। न चाभावयतः शान्तिः। अशान्तस्य कुतः सुखम्। अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरताम्। इन्द्रियाणां हि चरताम्। यन्मनो विधीयते। यन्मनो नु विधीयते। तदस्य हरति प्रज्ञाम्। तदस्य हरति प्रज्ञाम्। वायुर्नावमिवाम्भसि। वायुर्नावमिवाम्भसि। तस्माद्यस्य महाबाहो। तस्माद्यस्य महाबाहो। निगृहीतानि सर्वशः। निगृहीतानि सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यः। इन्द्रियाणीन्द्रियार्थेभ्यः। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां। या निशा सर्वभूतानां। तस्यां जागर्ति संयमी। तस्यां जागर्ति संयमी। यस्यां जाग्रति भूतानि। यस्यां जाग्रति भूतानि। सा निशा पश्यतो मुनेः। सा निशा पश्यतो मुनेः। आपूर्यमाणमचलप्रतिष्ठम्। आपूर्यमाणमचलप्रतिष्ठम्। समुद्रमापः प्रविशन्ति यद्वत्। समुद्रमापः प्रविशन्ति यद्वत्। तद्वत्कामायं प्रविशन्ति सर्वे। तद्वत्कामायं प्रविशन्ति सर्वे। स शान्तिमाप्नोति न कामकामी। स शान्तिमाप्नोति न कामकामी। विहाय कामान् यः सर्वान्। विहाय कामान् यः सर्वान्। पुमांश्चरति निःस्पृहः। पुमांश्चरति निःस्पृहः। निर्ममो निरहङ्कारः। निर्ममो निरहङ्कारः। स शान्तिमधिगच्छति। स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ। एषा ब्राह्मी स्थितिः पार्थ। नैनां प्राप्य विमुह्यति। नैनां प्राप्य विमुह्यति। स्थित्वा स्यामन्तकालेऽपि। स्थित्वा स्यामन्तकालेऽपि। ब्रह्मनिर्वाणमृच्छति। ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। सांख्ययोगो नाम। सांख्ययोगो नाम। द्वितीयोऽध्यायः। द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु।